अथ पञ्चपञ्चाशतमोऽध्यायः। कन्याराशेः हस्तनक्षत्रस्य चतुर्थचरणम्। शिव उवाच। हस्तिनानगरे देवी कायस्थो वसति प्रिये, केवलेति समाख्यातः तस्य स्त्रीकमलाशुभे। महाधनसमायुक्तो मद्यपानरतः सदा, वेश्यासुरतसंतृप्तो ब्राह्मणास्य विदूषकः। एकस्मिन् समये देवी कश्चिद् विप्रः समागतः, गङ्गाजलसमायुक्तो याचितं तेन भोजनम्। तच्छ्रुत्वा देहजक्रोधात् ब्राह्मणं दुर्वचोऽवदत्। सन्ध्यासमयमासाद्य विषं पीत्वा द्विजोऽमृतः, ततो बहुगते काले मरणं तस्य चाभवत्। तस्य पत्नी सती जाता तद्दिने च वरानने। बहून्यब्दसहस्राणि सत्यलोके वसत्तदा, सौख्यानि विविधान्यत्र प्रभुक्तानि वरानने। ततः पुण्यक्षये जाते मानुषत्वं पुनर्गतः, धनधान्यसमायुक्तो विप्रवंशे प्रजायते। जाताश्च बहवः पुत्रा गौराङ्गाः प्रियदर्शनाः, गुणज्ञारूपसम्पन्ना ज्ञानिनः प्रीतिवर्धनाः। द्वौ पुत्रौ शीलसम्पन्नौ चोद्वाहेन समायुतौ, पितुः कर्मवशात् देवी ब्रह्महत्या पुरायतः। राजरोगसमायुक्तौ जाया गर्भो विनश्यति, अस्य शान्तिं प्रवक्ष्यामि शृणु देवी पतिव्रते। विष्णोरराटमन्त्रेण लक्षजाप्यं च कारयेत्, दशांशं हवनं कुर्यात् तर्पणं मार्जनं तथा। वित्तस्य षडंशं च ब्राह्मणे दानमाचरेत्, वापि कूपतडागानि पथिमध्ये च कारयेत्। गामेकां कपिलां दद्यात् सवत्सां वस्त्रभूषितां, सुवर्णस्य कृतं विप्रं फलपञ्चदशस्य तु। दद्याद् विप्राय विदुषे सर्वप्राणिरथाय वै, हरिवंशश्रवणं चैव विधिपूर्वं च कारयेत्। पुत्रश्च जायते देवी गर्भपातश्च शाम्यति, काकवन्ध्या लभेत् पुत्रं निश्चयो नात्र संशयः। पुत्राणां मरणं देवी पूर्वपापप्रसङ्गतः, प्रायश्चित्तं विना देवी कुतः शान्तिमवाप्नुयात्। इति पञ्चपञ्चाशतमोऽध्यायः।